नमस्कारः, मम नाम रविकिशोरः। अहम् इंग्लैंड देशे वसामि। आईआईटी रूर्की संस्कृत भारती उभयोः मेलनेन आयोजितवान् सुभाषितं संस्कृतम् इति पाठ्यक्रमेण अहम् 30 वर्षाः अनन्तरं पुनरेकवारं संस्कृत भाषा पठामि। इदानीं जीवनपर्यन्तं अहम् संस्कृत भाषा पिपठिष्यामि। धन्यवादाः। नमस्ते, मम नाम इंदिरा नटराजन। अहम् यूनाइटेड अरब एमिरेट्स देशे अबुधाबी नगरे वसामि। अस्ति नास्ति तः अन्वय पर्यन्तं अष्टाधिक शत सुभाषितानि च केवलं पञ्चमासान्तरकाले पाठितवन्तः। अहम् सर्वान् पाठान् सरलतया अवगतवती। ममैव नूतन संस्कृत छात्रेभ्यः सुभाषितं संस्कृतं श्रेष्ठतमः पाठ्यक्रमः अस्ति। आईआईटी रुर्की संस्कृत क्लब संस्कृत भारत्योः प्रत्येक कार्यकर्तृभ्यः अहम् बहून् धन्यवादान् समर्पयामि। नमो नमः। श्री गुरुभ्यो नमः। मम नाम बलरामः। अहम् सऊदी अरेबिया देशे वसामि। अहम् जजान विश्वविद्यालये रसायनशास्त्र उपाचार्य अस्मि। संस्कृतं सुभाषितं इति कार्यक्रमाः बहूनि उत्तमाः अस्ति। गुरुत्रयः आईआईटी रूर्की सांस्कृतिक क्लब च संस्कृत भारती अपि सर्वे बहूनि धन्यवादः। राम राम। नमो नमः। मम नाम पीयूषः। अहम् केन्या देशे मोम्बासा नगरे वसामि। अहम् सुभाषितं संस्कृतम् इति पाठ्यक्रमे सहर्षं भागं गृहीतवान्। सुचित्रा महोदया, नंदकुमार महोदय एवं विश्वजित कुमार महोदय अस्मान् बहु उत्तम एवं सम्यक् रीत्या पाठितवन्तः। तेषां कृते अहं बहु धन्यवादान् समर्पयामि। आईआईटी रूड़की संस्कृत क्लब एवं संस्कृत भारत्याः कार्यकर्तॄणां कृते अपि अहं बहु धन्यवादान् समर्पयामि। कृतज्ञोऽस्मि अहं, धन्योऽस्मि अहं। जयतु संस्कृतं, जयतु मनुकुलं। नमो नमः। नमो नमः। मम नाम शैलेशः। अहम् लंडने वसामि। अहम् छात्रः। संस्कृतं पठामि। मया संस्कृतभाषा रोचते। संस्कृतसुभाषितस्य कोर्सेण मां संस्कृतं ज्ञानं नूनम् आप्यायेत्। संस्कृतभाषा देववाणी, नैव क्लिष्टा न च कठिना। अहम् मनसा सततं स्मरणीयं, वचसा सततं वदनीयं। किं स्मरणीयं, किं वदनीयं? संस्कृतम्। अस्तु, धन्यवादः। मम नाम मंगला शंकर। अहम् अमेरिका देशे न्यूयॉर्क नगरे वसामि। सुभाषितं संस्कृतं आईआईटी रूर्की संस्कृत भारती मह्यं बहु रोचते। इतः पूर्वम् अहं संस्कृतं सम्भाषणं कर्तुं न जानामि। एषां कक्षायां ज्ञानवर्धनार्थम् अवगन्तुं च उपयुज्यते। सर्वेभ्यः गुरुभ्यः मम कोटि कोटि धन्यवादः। नमो नमः। मम नाम किरण बाला गुप्ता। अहं अमेरिका देशे न्यूयॉर्क राज्ये दीर्घ द्वीपे वसामि। पंच कोर्स मध्ये वयम् अष्टोत्तर शतम् सुभाषितम् पठितवन्तः। प्रत्येक सुभाषिते बहु ज्ञानम् वर्तते। अस्माकं शिक्षकाः बहु सम्यक् पाठितवन्तः। मम सौभाग्यः अहम् एतेभ्यः शिक्षकेभ्यः पठितुम् अवसरं प्राप्नोमि। बहु बहु धन्यवादः। जयतु संस्कृतं, जयतु भारतं। नमस्ते। नमो नमः। मम नाम सरोजा। अहम् उत्तर अमेरिका देशे कैलिफोर्निया राज्ये अर्बैन नगरे वसामि। सुगंध सहित सुवर्ण पुष्पमिव संस्कृत भाषा अध्ययनं अष्ट अधिक शत सुभाषितेन सह अत्यंत सुंदरं आसीत्। अस्मिन् कक्षायां भाषा अध्ययन सोपान चतुष्टयं श्रवणं, भाषणं, पठनं, लेखनं अति सुलभतया अनुसृता।
काव्यशास्त्रविनोदेन कालो गच्छति धीमता। तदैव जगत्सर्वं करोनाकाले व्याकुला अस्ति। तदा सौभाग्यवशात् वयं सर्वे देवभाषा पठितवन्तः। सुचित्रा महोदय च, नंदकुमार महोदय च, विश्वजित महोदय च अमरवाण्याः प्रीतिपूर्वकं आनन्देन पाठनम् अत्यन्तरमणीयम् आसीत्। मम सुरभाषा सम्भाषणसामर्थ्यं च ज्ञानं च दिने दिने शनै शनै वर्धमानम् आसीत्। संस्कृत माता चरणकमलयो श्रद्धा पुष्पांजलि रूपेण देवभाषा अध्ययनं करोमि। मम गृहं संस्कृतगृहं कर्तुम् इच्छामि। अस्य बृहत् कार्यक्रमस्य सफलता बहूनां कार्यकर्तॄणां प्रयत्नेन जातः। सर्वे गुरूणां कार्यकर्तॄणां IIT रूर्की च संस्कृतभारती च कार्यकर्तॄणां मम हार्दिक प्रणामाः। कोटि कोटि धन्यवादाः। नमो नमः। धन्यवादः। हरि ओम्। मम नाम भरणी। अहम् ऑस्ट्रेलिया देशे सिड्नी नगरे वसामि। संस्कृत भारती IITR क्लब द्वारा आयोजित सुभाषितं संस्कृतं पाठ्यक्रमं द्वारा अहम् सुलभेन संस्कृत अभ्यासं कृत्वा किञ्चित् किञ्चित् संभाषणं करोमि। भगवद्गीताम् अपि अहम् किञ्चित् किञ्चित् अवगन्तुं शक्नोमि। धन्यवादः सर्वेभ्यो आचार्यान् कार्यकर्तारः। हरिः ओम्। सर्वेभ्यः नमस्कारः। अहम् इण्डोनेशिया देशात् कर्पकं चन्द्रशेखरन् वदामि। उत्तमरीत्या संयोजित सुभाषितं संस्कृतं पाठ्यक्रमेण मम संस्कृतज्ञानम् अभिवर्तते। तत्कारणात् भाषणम् अपि कर्तुम् आत्मविश्वासं धैर्यं च लभते। व्याकरणं सन्धिः समासः कृदन्तां ज्ञानम् एवं स्वयमेव सुभाषितानि पदच्छेदम् अन्वयं कर्तुम् ज्ञानं प्राप्तवती। मां गुरून् एवं IIT स्वयं सेवकान् वन्दनं करोमि एवं धन्यवादम् अर्पयामि। धन्यवादः। नमो नमः सर्वेभ्यः। नववर्ष शुभाशयाः। मम नाम विजयमाला। अहं UAE देशे दुबई नगरे वसामि। सुभाषितं संस्कृतं पाठनं कृते सर्वेभ्यः गुरुभ्यः बहवः धन्यवादः। अनेककोटि नमस्कारं च। एषः कोर्स् उत्तमः कार्यक्रमः आसीत्। अहम् आनन्देन संस्कृतपठनं प्रारभ्य सम्भाषणधैर्यम् आगत्य अद्य किञ्चित् संस्कृतम् अवगच्छामि, वक्तुं प्रयत्नं करोमि च। पाठनं कृते अपि मम इच्छा वर्तते। एतस्य पाठ्यक्रमस्य सफलता बहूनां कार्यकर्तॄणां प्रयासेन एव प्राप्तुं शक्यते। सर्वेषां कृते प्रणाम। जयतु संस्कृतं, जयतु भारतम्। नमो नमः। मम नाम गिरिधरः। अहम् ऐर्लैंड देशे डब्लिन नगरे वसामि। सुभाषितं संस्कृतं कार्यक्रमः उत्तमः अस्ति। तस्मै अहम् सर्वेभ्यः शिक्षकेभ्यः च अभिज्ञाभ्यः च नमामि। नमस्ते। मम नाम वरुणः। अहम् क्वेत देशे वसामि। अहम् कार्मल विद्यालये एकादश कक्षायां पठामि। सुभाषितं संस्कृत कार्यक्रमः उत्तमम् अस्ति। धन्यवादः। नमो नमः। मम नाम संतानकृष्णः। अहम् सकुटुम्बं फिलिपीन्स् देशे वसामि। सुभाषितं संस्कृतं कार्यक्रमः अति उत्तमः अस्ति। गतवर्षे सुभाषितं संस्कृतं कार्यक्रमः मह्यं श्रेष्ठा घटना आसीत्। कार्यक्रमस्य अध्यापकानाम् आयोजकानां संस्कृतभाषा प्रति मन्यु दीक्षा च अतिप्रशंसनीयसन्ति। बहु धन्यवादः।